धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठी देव्यै नमो नमः। स्वागतम् अत्र भवतां सर्वेषां संस्कृतानुरागिणां संस्कृत साप्ताहिकी कार्यक्रमेऽस्मिन्। अहम् अस्मि उद्घोषिका साधना शर्मा। नूतनम् अङ्कम् आदाय अद्य भवतां भवतीनां च मनोरञ्जनार्था उपस्थिता अस्मि। प्रियाः संस्कृतानुरागिणः श्रोतारः, जानन्ति वा संस्कृतस्य अनुरागी डॉक्टर लुडविग् स्टर्नबाख् येन महासुभाषित संग्रहे संकलितानि सुभाषितानि सुभाषितांशे अद्य श्रावयति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। महासुभाषित संग्रहस्य इदं सुभाषितं शृण्मः तावत्। अनन्तपारं किल शब्दशास्त्रम् स्वल्पं तथायुः बहवश्च विघ्नाः सारं ततो ग्राह्यमपास्य फल्गुः हंसैः यथा क्षीरमिवाम्बुमध्यात्। इस संसार में शास्त्र अनंत कहे गए हैं, जिनकी कोई सीमा नहीं और इनको पढ़ने का सभी के पास समय भी नहीं। इसीलिए विद्वानों ने बताया है कि शास्त्रों से केवल मुख्य बातों को उसी प्रकार से ग्रहण करना चाहिए जिस प्रकार हंस जल में से केवल दूध को ग्रहण करता है। श्रुतम् अस्माभिः सुभाषितम् उक्तमपि नीरक्षीर विवेकेतु हंसो हंसः बको बकः। प्रियाः रसिकाः अस्माकं श्रोतारः, शङ्करः साक्षात् आदि शङ्कराचार्येण कृतं चरपट-पञ्जरिका स्तोत्रं प्रस्तौति अस्माकं सहयोगी रूपलाल शर्मा प्रसंगांशे। भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रियकरणे अग्रे वह्निः पृष्ठे भानु रात्रौ चिबुकसमर्पितजानु करतलभिक्षा तरुतलवासः तदपि न मुञ्चत्याशापाशः भज गोविन्दं भज गोविन्दं भज गोविन्दं मूढमते। अहो रमणीया अस्ति इयं स्तुतिः। इदानीं सर्वकालिकीं वार्तां शृणुमः साप्ताहिकी वार्तायाम्। साप्ताहिकी वार्तां प्रस्तौति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया राष्ट्रपति भवने राष्ट्रपतेः अंगरक्षकेभ्यः सम्मानस्वरूपेण पुरस्काराः प्रदत्ताः। नवदिल्ल्यां प्रधानमन्त्री संग्रहालयं द्रष्टुं सितम्बर मासं यावत् लक्षाधिकाः जनाः समागताः। रक्षामन्त्रिणा राजनाथ सिंहेनोदीरितं यत् संसदि प्रस्तावित प्रस्तावस्य कार्यान्वयन केन्द्रस्य उद्देश्यं पाकिस्तान अधिगृहीत गिलगित
बाल्टिस्तान सदृश क्षेत्रेषु पुनः प्रतिपादनं वर्तते। गृहमन्त्री अमितशाहः प्रोक्तवान् यत् 24-उत्तर-2000 यावत् सर्वेषु राज्येषु राष्ट्रिय अन्वेषण अभिकरणस्य कार्यालयाः समुद्घाटयिष्यन्ते। केन्द्रीय गृह सहकारिता मन्त्रिणा अमितशाहेन सूरजकुण्ड परिसरे चिन्तन शिबिरात् पूर्वे दिवसे स्वीय सम्बोधनं प्रसारितम्। स्वास्थ्य परिवार कल्याण मन्त्रालयेन केरल राज्ये एवियन इन्फ्लुएंजा महारोगस्य प्रकोपम् अन्वीक्षितुम् उच्चस्तरीयं दलमेकं नियोजयितुं निर्णयो विहितः। भारतीय क्रिकेट नियन्त्रण मण्डलेन पुरुष महिला क्रिकेट क्रीडकैः समानरूपेण शुल्कोद्घोषणा विहितास्ति। श्रुताः अस्माभिः वार्ताः। ज्ञान विज्ञान प्रभागे अद्य अस्माभिः सह केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य सह आचार्याः सुज्ञान कुमार मोहन्ती सन्ति। संवादं साधयन्ति अस्माकं सहयोगी पुरुषोत्तम शर्मा। नमस्करोमि आचार्यवर। सर्वादौ ज्ञातुमिच्छामि यत् शास्त्रेषु नवाचारः इत्यनेन कोऽभिप्रायः। नमो नमः। शास्त्रेषु नवाचारः इत्यस्य अर्थः नवीन सन्दर्भेषु प्राचीन शास्त्राणां प्रयोगः तथा शास्त्रीय अनुसंधान क्षेत्रे नवीन वैज्ञानिक तंत्राणां प्रयोगः। आधुनिक सन्दर्भेषु प्रायोगिकतायाः प्रवृत्तिः नवाचारस्य नवोन्मेषस्य च आधारभूमिः। शास्त्रेषु नवाचार प्रयोगद्वारा प्राचीन शास्त्राणाम् आधुनिक परिस्थितिषु उपयोगिता प्रतिष्ठते। अन्तर्जालस्य वेबसाइट्स् इत्यस्य संगणकस्य कंप्यूटर्स् इत्येतेषां माध्यमसमुच्चयस्य मल्टीमीडिया इत्यस्य प्रयुक्तितन्त्रांशानाम् एप्लिकेशन् सॉफ्टवेयर्स् इत्येतेषां च प्रयोगद्वारा शास्त्रीय नवाचार क्षेत्रे नवीन क्रान्तिः आविष्कृता। एतेन तथ्यानां संग्रहे सरलता, दत्तांशानां प्रस्तुतौ सहजता तथा नवीनाविष्कृतेः अपावृताभिगमे पटुता आयाति। भवता भर्तृहरि विरचितस्य नीतिशतकस्य लिप्यन्तरणं कृतमस्ति। कीदृशं तत् लिप्यन्तरणकार्यम् अवर्तत कृपया बोधयन्तु। ओम। भर्तृहरिणा नीतिशतकं, शृङ्गारशतकं तथा वैराग्यशतकमिति त्रीणि शतककाव्यानि रचितानि, येषां प्रायः सर्वासु भारतीयभाषासु भारतीयलिपिषु च भारतात् बहिरपि यूरोपादिषु पारेसहस्रं संस्करणानि प्रकाशितानि सन्ति। परन्तु तेषु नैकमपि संस्करणं शारदा मातृकाम् अवलम्ब्य लभ्यते। श्रीमता दामोदर कोसंबी महोदयेन प्रायः 400 मातृकाः अवलम्ब्य भर्तृहरि शतकत्रयं प्रकाशितम्। परं तेन एकापि शारदा मातृका नैव आश्रिता आसीत्। इदं प्रथमतया मया भर्तृहरि रचितस्य शारदा मातृका आविष्कृता, यस्याः देवनागरी लिप्यन्तरणेन सह समालोचनात्मकं सम्पादनं मया कृतमस्ति, यस्य प्रकाशनं DK प्रिंट वर्ल्ड न्यू दिल्ली पक्षतः अचिरेण जायमानम् अस्ति। शारदालिपेः देवनागर्यां लिप्यन्तरणे किमपि काठिन्यम् अनुभूतम् उत सारल्येनैव कार्यं सम्पन्नम्? सत्यम्। यदा नीतिशतकस्य शारदा मातृका प्रथमवारं मम दृष्टिपथम् आगता, तदानीं कोरोना महाव्याधिः प्रारब्धः आसीत्। तेन इतस्ततः गमनागमने प्रतिबन्धः आसीत्। शारदा लिपिज्ञानं तु पूर्वं नासीत् मम, परन्तु अन्तर्जालमाध्यमानां प्रयुक्तितन्त्रांशानां च प्रयोगद्वारा मया शारदालिपिवाचनस्य अभ्यासः कृतः। कतिचित्सु सन्देहस्थलेषु प्रोफेसर वसन्तकुमार भट्ट महोदयानां तथा डॉक्टर प्रकाश पाण्डेय महोदयानां सहयोगः अन्तर्जालमाध्यमेन लब्धः, येन नीतिशतकस्य लिप्यन्तरकरणे सरलता जाता। आचार्यवर, आधुनिके काले
नवाचारप्रयोगः विशेषतां भजमानः अस्ति। तावत् ज्ञातुमिच्छामि यत् शास्त्रेषु नवाचारोपयोगः नवीनत्वम् उत्पादयति अथवा एतेन प्राचीनज्ञानस्य सरलीकरणमात्रमेव भवति। महोदय, शास्त्रेषु नवाचारोपयोगद्वारा प्राचीनज्ञानस्य न केवलं नवीनत्वम् उत्पद्यते, अपितु नवीनसन्दर्भेषु आधुनिकपरिस्थितिषु च शास्त्राणाम् उपयोगिता सिद्ध्यति, येन समाजस्य जनसामान्यस्य च हिताय प्राचीनशास्त्राणां व्यापकतया प्रयोगे सौकर्यं भवति। अस्माकं संस्कृताध्येतृभ्यः श्रोतृभ्यः नवाचारदिशि प्रोत्साहनाय भवतां मार्गदर्शनं यच्छन्तु आचार्य। साधु। वर्तमानकाले पर्यावरणे, स्वास्थ्ये, मानवीयसंवेदनासु, पारिवारिक-सामाजिक-सम्बन्धेषु, वैयक्तिकचरित्रेषु च या विभीषिका दृश्यते, तदा सम्पूर्णस्य विश्वस्य दृष्टिः भारतं, भारतीयतां च प्रति आकृष्यते। भारतीयज्ञानपरम्परा जाति-धर्म-वर्णादि-निर्विशेषैः सकललोककल्याणकारिणी अस्ति। अतः एतत् सर्वं मनसि निधाय संस्कृताध्येतृभिः, संस्कृतानुसन्धातृभिश्च संस्कृतशास्त्राणां युगधर्मितादृष्ट्या अध्ययनम् अनुसन्धानं च कर्तव्यम्। समकालमेव तैः अन्तर्जालस्य, सङ्गणकस्य, माध्यमसमुच्चयस्य, प्रयुक्तितन्त्रांशानां च प्रयोगे अपि पटुता अर्जनीया, येन नवाचारे, नवोन्मेषे च तेषाम् अग्रभूमिका भवेत्। भारतस्य यशस्वी प्रधानमन्त्रिणा श्रीमता नरेन्द्र मोदिना, शिक्षामन्त्रिणा श्रीमता धर्मेन्द्र प्रधानेन च भारतीय ज्ञानपरम्परायाः अनुप्रयोगपुरस्सरं नवीनशिक्षानीतिः प्रवर्तिता अस्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य माननीय कुलपतयः प्रोफेसर श्रीनिवास वरखेडी महोदयाः संस्कृतशास्त्रेषु नवाचारप्रयोगाय छात्रान्, शिक्षकान्, अनुसन्धातॄंश्च सदैव प्रोत्साहयन्ति। अतः अस्माभिः पुनरपि विश्वस्मिन् विश्वे नवाचारप्रयोगद्वारा भारतीयज्ञानपरम्परायाः संस्कृतशास्त्राणां च संरक्षणं, संवर्धनं, लोककल्याणाय च तत्प्रयोगः कर्तव्यः। एतद्देशप्रसूतस्य सकाशाद् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। ओम्। आकाशवाण्या सह संवादाय भवता निजसमयः कल्पितः, तदर्थं भवद्भ्यः भूरिशो धन्यवादाः। नमो नमः। नूनं ज्ञानप्रदोऽयं साक्षात्कारः। दिग्दर्शनांशे संस्कृतजगतः नानाविधां वार्तां श्रावयति अस्माकं सहयोगी सुरेश चन्द्र शर्मा। संस्कृत भारती देहली संस्कृत प्राच्य विद्याध्ययन संस्थानं जवाहरलाल नेहरू विश्वविद्यालयः तथा च भारतीय ज्ञान प्रणाली प्रभागः भारत सर्वकारः एतासां संस्थानां संयुक्त तत्वाधाने संस्कृतं तथा आन्तरिक विकासः इति विषये जवाहरलाल नेहरू विश्वविद्यालये राष्ट्रिया संगोष्ठी समानुष्ठिता। एतस्यां राष्ट्रिय संगोष्ठ्यां मुख्य वक्तृरूपेण भाषमाणः राष्ट्रिय स्वयंसेवक संघस्य सह कार्यवाह डॉक्टर कृष्ण गोपालः संस्कृत भाषायाः विषये स्वविचारान् प्रकटितवान्। विशिष्य मानसिक बौद्धिक आध्यात्मिक विकासः संस्कृताध्ययनेन परिपूर्णतां याति। उद्घाटन सत्रे अध्यक्षतां कुर्वन् शिक्षाविद संस्कृत भारत्याः पूर्वाध्यक्षश्च प्रोफेसर चांद किरण सलूजा महोदयः अवदत् यत् समस्त भारतीय भाषाणां पोषिकारूपेण भारतम् एकसूत्रग्रथने च संस्कृतस्य योगदानेन वयं सुपरिचिताः स्म। धर्मार्थकाममोक्षाणां सम्यक् ज्ञानाय संस्कृत ज्ञानं परम् आवश्यकम्। संस्कृत भाषायाः प्रसाराय संस्कृत भारत्याः समेऽपि प्रयासाः श्लाघनीयाः सन्ति।
अस्माभिरपि संस्कृतभाषायाः उत्थानाय सदैव प्रयत्नीयम्। अस्मिन्नेव सत्रे विशिष्टातिथिरूपेण समुपस्थिता जवाहरलाल नेहरू विश्वविद्यालयस्य कुलपतिवर्या प्रोफेसर शान्तिश्री धूलिपुडी पंडित महोदया उक्तवती यत् संस्कृतं सर्वासां भाषाणां मूलत्वेन अवस्थिता, अतस्तस्यां ज्ञान विज्ञान क्षेत्रे नवोन्मेष शोधस्य पर्याप्ताः सम्भावनाः सन्ति। श्रुताः अस्माभिः संस्कृत जगतः वार्ताः। भो बालाः, सम्प्रति क्रमः बालेभ्यः बालमनोवल्लरी प्रभागे श्रावयति कविताम् अस्माकं सहयोगी दिव्यानन्द झाः। प्रियाः बालाः, अद्य वयम् एकां कवितां पठामः। कवितायाः शीर्षकम् अस्ति एको देवः। प्रथमम् अहं वदामि, भवन्तः अनुवदन्तु। एको देवो लोकेषु, एका शक्तिः सर्वत्र, एकं ब्रह्म परमात्मा, एकीकरणं कर्तव्यम्, द्वौ हस्तौ उपयुज्य, द्वौ कर्णौ उद्घाट्य, द्वे नेत्रे उन्मील्य, सर्वद्वन्द्वं जेतव्यम्, सर्वद्वन्द्वं जेतव्यम्। श्रुता मधुरा कविता अस्माभिः। संस्कृतं नूनं विश्वम् एकसूत्रे निबध्नाति। संस्कृत भाषा अधिकरूपेण प्रयुज्यते। वयं सर्वेपि जानीमः मत्तूरस्थले यत् स्थलं कर्णाटक प्रदेशे अस्ति। एक भारत श्रेष्ठ भारत अंशे प्रस्तौति पञ्चवाक्यानि अस्माकं सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति सद्यैव किं पर्व आमानितम्। पहला वाक्य है अभी कौन सा पर्व मनाया गया है। कन्नड़ में इग याव हब्बवन्नु आचरिಸಲಾಗುತ್ತದೆ। द्वितीयं वाक्यमस्ति सद्यैव दीपावली पर्व आमानितम्। दूसरा वाक्य है अभी दीपावली पर्व मनाया गया है। कन्नड़ में ಈಗಷ್ಟೇ ದೀಪಾವಳಿ ಹಬ್ಬವನ್ನು ಆಚರಿಸಲಾಗಿದೆ। तृतीयं वाक्यमस्ति दीपावल्यां जनाः किं कुर्वन्ति। तीसरा वाक्य है दीपावली पर लोग क्या करते हैं। कन्नड़ में दीपावलिय दिवस जनरू ಏನ ಮಾಡ್ತಾರೆ। चतुर्थं वाक्यमस्ति दीपावल्यां जनाः महालक्ष्म्याः पूजनं कुर्वन्ति। चौथा वाक्य है दीपावली पर लोग महालक्ष्मी की पूजा करते हैं। कन्नड़ में दीपावलिय दिन जनरू महालक्ष्मी पूजे ಮಾಡ್ತಾರೆ। पंचमं वाक्यमस्ति अस्मिन् दिने जनाः परस्परं सुखपूर्वकं मिलन्ति। पांचवा वाक्य है इस दिन लोग एक दूसरे से सुखपूर्वक मिलते हैं। कन्नड़ में आ दिन जनरू परस्पर भेटी आगतरे। दीपावली पर्व सम्प्रति एव गतम्। विदेशे अपि व्हाइट हाउस इत्यत्र दीपावली पर्व आयोजितम्। भो अन्वीक्षकी जिज्ञासवः अन्वीक्षकी प्रभागं प्रति सरामः। अक्टोबर मासस्य 24तमे दिनाङ्के दीपावली पर्व आसीत्। अस्मिन्नेव दिनाङ्के मुगल शासकः जहांगीर आगरायां शासने अतिष्ठत्। संयुक्तराष्ट्रस्य स्थापना अपि जाता। 25तमे दिनाङ्के सूर्यग्रहणमासीत्। स्वतन्त्र भारतस्य प्रथमा लोकसभा निर्वाचन प्रक्रिया प्रारब्धा। 26तमे दिनाङ्के अन्नकूट पर्व गोवर्धन पर्व अपि आसीत्। जम्मू कश्मीरः भारते सम्मिलितः अस्मिन्नेव दिवसे, अतः प्रवेश दिवसः अपि उच्यते। 27तमे दिनाङ्के भ्रातृ द्वितीया पर्व आमान्यते। 28तमे दिनाङ्के षष्ठी पर्वणः नहाय खाय। श्रुता अस्माभिः अन्वीक्षिकी वार्ता। भो सुहृद्वर्याः, इदानीं समागता अस्ति अवसानवेला। भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यम् ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकम् ईमेल सङ्केतः वर्तते sanskritsaaptahiki@gmail.com sanskritsaaptahiki@gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत्पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्।